गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीं ईश्वरीं सर्वभूतानां तामिवं मनसत्काममाकूतिं वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रियश्यतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चेक्लित् वस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आदां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः दानां परिवर्तिनीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विभुतं भावो दास्यो श्वानविन्देयं पुरुषानहम् ॐ महालक्ष्मै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्ति शान्ति शान्ति।